भविष्यपुराणम् उत्तरपर्व चतुर्विंशत्यधिकशततमोऽध्यायः रुद्रस्नानविधिवर्णनम्। युधिष्ठिर उवाच रुद्रस्नानविधानं मे कथयस्व जनार्दन। सर्वदुष्टोपशमनं सर्वशान्तिप्रदं नृणाम्। श्रीकृष्ण उवाच देवसेनापतिं स्कन्दं रुद्रपुत्रं दुरासदम् अगस्त्यो मुनिशार्दूलः सुखासीनमुवाचः। सर्वज्ञोऽसि कुमारत्वं प्रसादाच्चङ्करस्य वै स्नानं रुद्रविधानेन ब्रूहि कस्य कथं भवेत्। रुद्र उवाच मृतप्रजातो या नारी दुर्भगा सुतवर्जिता या सुते दुहितां वन्ध्य स्नानमासां विधीयते। अष्टम्यां वा चतुर्दश्याम् उपवासपरायणा ऋतुशुद्धे चतुर्थेऽह्ने प्राप्ते सूर्यदिनेऽथवा नद्योस्तु सङ्गमे कुर्यान् महानद्योर्विशेषतः शिवालयेऽथवा गोष्ठे विविक्ते वा गृहाङ्गणे। आहिताग्निं द्विजं शान्तं धर्मज्ञं सत्यशीलिनं स्नानार्थं प्रार्थयेद्देवं निपुणं रौद्रकर्मणि। ततस्तो मण्डपं कुर्याच्चतुरस्रमुदगतं बद्धचन्दनमालं तु गोमयेनोपलेपितम्। तन्मध्ये श्वेतरजसा सम्पूर्णं पद्ममालिकेत् मध्ये तस्य महादेवं स्थापयेत् कर्णिकोपरि। दद्याद्दलेषु शक्त्यादींश्चतुर्थविधिपूर्वकम् इन्द्रादिलोकपालांश्च दलेष्वन्येषु विन्यसेत्। देवीं विनायकं चैव स्थापयेत् तस्य पार्श्वतः। दत्वार्घं गन्धपुष्पं च धूपदीपं गुडौदनम् भक्ष्यान्नानाविधान् दद्यात् फलानि विविधानि च। चतुष्कोणेषु भृङ्गारम् अश्वत्थदलभूषितम् एकैकं विन्यसेत् ब्रह्मन् सर्वौषधी समन्वितम्। चतुर्दिशं मण्डपस्य दद्याद्भूतबलिं ततः। आग्नेयां दिशि कर्तव्यं मण्डपस्य समीपतः अग्निकार्यं शुभे कुण्डे पुष्पपत्रैरलङ्कृते। लवणं सर्षपैर्युक्तं घृतेन मधुना सह मानस्तोक्येन जुहुयात् कृतहोमेन नवग्रहे। द्वितीयमग्निकार्यस्य कर्तारं ब्राह्मणं कुरु रुद्रजापकमाचार्यं सितचन्दनचर्चितम्। सितवस्त्रपरिधानं सितमालाधरं शुभं शोभितं कङ्कणैकण्ठ्यैः कर्णवेष्टाङ्गुलीयकैः। मण्डलस्य समीपस्थो जपेद् रुद्रान् विमत्सरः यावदेकादश गताः पुनरेव जपेत्तु तान्। देवमण्डलवत्कार्यं द्वितीयं मण्डलं शुभम्। तस्य मध्ये तु सा नारी श्वेतपुष्पैरलङ्कृता
श्वेतवस्त्रैश्च सञ्चन्ना श्वेतगन्धानुलेपिता सुखासनोपविष्टायाम् आचार्यो रुद्रचिन्तकः अभिषिञ्चे ततश्चैव नामर्कपत्रपुटाम्बुना चतुष्षष्टिविधेनैव रुद्रेणैकादशेन तु शतानि सप्तपर्णानां चतुर्भिरधिकानि तु अच्छिद्राणां मनूनां च स्नानार्थं विनियोजयेत् अश्वत्थानात् गजस्थानात् वल्मीकात् सङ्गमात् ह्रदात् वेश्यगणात् राजगृहात् गोष्ठदानीय वै मृदः सर्वौषधिं रोचनां च नदीतीर्थोदकानि च एतान् संक्षिप्य कलशे शिवसंज्ञे सुपूजिते आपादतलकेशं च कुक्षी चैव विशेषतः सर्वाङ्गं लेपयेन्नार्याः सुशीला काचिदङ्गना रुद्राभिजप्तेन ततः स्नापयेत् कलशेन तां तोयपूर्णाष्टकलशैरश्वत्थदलपूरितैः सर्वतो दिक्स्थितैः पश्चात् स्नापयेत् सफलाक्षतैः एवं स्नात्वा स्नापकाय दद्याद्गां काञ्चनं तथा हेतोरप्यत्र निर्दिष्टा दक्षिणा गोपयस्विनी ब्राह्मणानामथान्येषां स्वशक्त्या पाण्डोनन्दन गोवत्स काञ्चनादीनि दत्त्वा सर्वं क्षमापयेत् कृतेनानेन राजेन्द्र रुद्रस्नानेन भामिनी सुभगा सुखसंयुक्ता बहुपुत्रा च जायते सर्वेष्वपि मासेषु ब्राह्मणाभिमते शुभम् तस्मादवश्यं कर्तव्यं पुत्रश्रीसुखमिच्छत या स्नानमाचरति रुद्रमिति प्रसिद्धम् श्रद्धान्विता द्विजवरानुमतानताङ्गी दोषान्निहत्य सकलान् स्वशरीरभागात् भर्तुप्रिया भवति भारत जीववत्स भर्तुप्रिया भवति भारत जीववत्स इति श्री भविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे रुद्रस्नानविधिवर्णनं नाम 24-शतोत्तरशततमोऽध्यायः।